നമസ്കാരം ഓം നമശിവായ ചാനലിലേക്ക് എല്ലാവർക്കും സ്വാഗതം ദൈവികമായിട്ടുള്ള കാര്യങ്ങൾ ഭക്തിയോടുകൂടി കേട്ടാൽ അതിൻ്റെ ഫലം എല്ലാവർക്കും കിട്ടുന്നതാണ് ഈ മന്ത്രങ്ങൾ എന്നും ജപിക്കാൻ ശ്രമിക്കുക രോഗങ്ങൾ മാറാനും വിവാഹ തടസ്സം മാറാനും ശനിദോഷം തീരാനും കടം കൊടുത്തുള്ള പൈസ തിരിച്ചു കിട്ടാനും കാര്യം സാധിക്കും അയ്യപ്പസ്വാമിയെ മനസ്സിൽ വിചാരിച്ച് ജപിക്കാൻ ശ്രമിക്കുക എല്ലാവർക്കും അതിൻ്റെ ഫലം കിട്ടുന്നതാണ് षड्रूपमन्त्रम् ॐ हरिहरपुत्राय नमः हयारूढाय नमः वेदवन्दिताय नमः त्रिशक्तिधराय नमः मनोहर नमः ज्ञानदायिने नमः षड्रूपमन्त्रं मूनराशिं च ओ हरिहरपुत्राय नमः हयारूढाय नमः वेदवन्दिताय नमः त्रिशक्तिधराय नमः मनोहरवेषधारिणे नमः ज्ञानदायिने नमः ॐ हरिहरपुत्राय नमः हयारूढाय नमः वेदवन्दिदाय नमः त्रिशक्तिधराय नमः मनोहर नमः ज्ञानदायिने नमः गायत्री ओ भूतनादाय विद्महे भवपुत्राय धीमहे तन्न शास्त्रप्रचोदयात् ुधनाथाय विद्महे भवपुत्राय धीमहे तन्न शास्त्र प्रचोदयात् ॐ भूदनादाय विद्महे भवपुत्राय धीमहे तन्न शास्त्र प्रचोदयात् ॐ गृं पराय परमात्मने परब्रह्मणे भूदनाथाय भूदादिभाय ह्रीं हूं फट् स्वाहा ॐ गृं पराय परमात्मने परब्रह्मणे भूदनाथाय भूदादिपाय ह्रीं हूं फट् स्वाहा ॐ गृं पराय परमात्मने परब्रह्मणे भूदनादाय भूदादिबाय ह्रीं हूं फट् स्वाहा प्रभापतिमन्त्रम् ॐ क्रीं वरदाय दिव्यमूर्तये प्रभापदये लौकिकसुखदायकाय ह्रीं गृं नमो नम स्वाहा ॐ ग्रीं वरदाय दिव्यमूर्तये प्रभापदये लौकिकसुगदायकाय ह्रीं गृं नमो नमः स्वाहा ॐ ग्रीं वरदाय दिव्यमूर्तये प्रभापदये लौकिकसुखदायकाय ह्रीं गृं नमो नमः स्वाहा षड्रूपमन्त्रम् ॐ हरिहरपुत्राय नमः हयारूढाय नमः वेदवन्दिदाय नमः त्रिशक्तिधराय नमः मनोहरवेषधारिणे नमः ज्ञानदायिने नमः हरिहरपुत्राय नमः हयारूढाय नमः वेदवन्दिताय नमः त्रिशक्तिधराय नमः मनोहरवेषधारिणे नमः ज्ञानदायिने नमः ॐ हरिहरपुत्राय नमः हयारूढाय नमः वेदवन्दिदाय नमः त्रिशक्तिधराय नमः मनोहर वेषधारिणे नमः ज्ञानदायिने अय्यप्पगायत्री ॐ भूतनादाय विद्महे भवपुत्राय धीमहि तन्न शास्त्रप्रचोदयात् ुदनाथाय विद्महे भवपुत्राय धीमहे तन्न शास्त्र ॐ भूदनादाय विद्महे भवपुत्राय धीमहे तन्न शास्त्रप्रचोदयात् भूदनादमन्त्रम् ॐ गृं पराय परमात्मने परब्रह्मणे भूदनाथाय भूदादिभाय ह्रीं हूं फट् स्वाहा ॐ ग्रूं पराय परमात्मने परब्रह्मणे भूदनाथाय भूदादिपाय ह्रीं हूं फट् स्वाहा ॐ ग्रूं पराय परमात्मने परब्रह्मणे भूदनादाय भूदादिबाय ह्रीं हूं फट् स्वाहा प्रभापतिमन्त्रम् ॐ क्रीं वरदाय दिव्यमूर्तये प्रभापदये लौकिकसुगदायकाय ह्रीं गृं नमो नम स्वाहा ॐ क्रीं वरदाय दिव्यमूर्तये प्रभापदये लौकिकसुगदायकाय ह्रीं ग्रूं नमो नमः स्वाहा ॐ ग्रीं वरदाय दिव्यमूर्तये प्रभापदये लौकिकसुखदायकाय ह्रीं ग्रूं नमो नमः स्वाहा